तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषम् गिरिशन्तहस्ते विभक्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु माहि पुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमित्यगत यक्ष्मगुम् सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषत् अधेकश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौजस्ताम्रो अरुण उत बभ्रः सुमङ्गलः ये देवागुम् रुद्र अभितो दिक्षु श्रुताः सहस्रसो मीषागुम् हेडलीमहे असौ यो वसर्पतिनीलग्रीवो विलोहितः उतैनम् गोप अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि स दृष्टो।